कर्मकारणमुच्यते योगारूढस्य तस्यैव श्रमः कारणमुच्यते यदा हिरेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धु नात्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मात्मनश्चितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवान् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु यथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा गूढस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी शम्लोष्टास्मकाञ्चनः मन्मित्रायुराधीन मध्यस्पृश्य भक्तुषु याधस्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततत्मात्मा रहति स्थिरः एकाकीयत चेत्तात्मा निराशीरपरिग्रहः कुतो देशे प्रतिष्ठाप्य स्थिरमासानमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरम् तन्नैकाग्रं मनः कृत्वा यदचित्तेन्द्रियः प्रियः उपविश्यासने युञ्ज्य योगमात्मविशुद्धये समं कायशिरो देवं धारयन्न चलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चान